देवि सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवि सर्वभूतेषु शान्तिरूपेण संस्थिता। या देवि सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। या देवि सर्वभूतेषु चिन्तारूपेण संस्थिता। या देवि सर्वभूतेषु चिन्तारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। नमस्तस्यै नमस्तस्यै नमो नमः। नमस्तस्यै। या देवि सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवि सर्वभूतेषु शान्तिरूपेण संस्थिता। या देवि सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। या देवि सर्वभूतेषु चिन्तारूपेण संस्थिता। या देवि सर्वभूतेषु चिन्तारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः।
देवि सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु शान्तिरूपेण संस्थिता या देवि सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु चिन्तारूपेण संस्थिता या देवि सर्वभूतेषु चिन्तारूपेण संस्थिता नमस्तस्यै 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 नमो नमः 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 नमस्तस्यै नमो नमः
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु
चिन्तारूपेण संस्थिता नमस्तस्यै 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 नमो नमः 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 या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता नमस्तस्यै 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 नमो नमः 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 नमस्तस्यै नमो नमः नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता नमस्तस्यै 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 नमो नमः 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 नमस्तस्यै नमस्तस्यै नमस्तस्यै
तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता, या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता, या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। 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 नमस्तस्यै नमो नमः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता, या देवी सर्वभूतेषु चिन्तारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः। नमस्तस्यै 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 नमो नमः।
ॐ